ॐ ॐ श्रीगुरुभ्यो नमः। नारायणीयं दशकं 2 श्लोकं 6। एवं भूत मनोज्ञता एवं भूत मनोज्ञता एवं भूत मनोज्ञता नवसुधा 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 निष्यन्द संदोहनम् निष्यन्द संदोहनम् निष्यन्द संदोहनम् एवं भूत मनोज्ञता नवसुधा एवं भूत मनोज्ञता नवसुधा एवं भूत मनोज्ञता नवसुधा निष्यन्द संदोहनम् निष्यन्द संदोहनम् निष्यन्द संदोहनम् एवं भूत मनोज्ञता नवसुधा निष्यन्द संदोहनम् एवं भूत मनोज्ञता नवसुधा निष्यन्द संदोहनम् एवं भूत मनोज्ञता नवसुधा निष्यन्द संदोहनम् त्वद्रूपं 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 परचित् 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 रसायनमयं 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 त्वद्रूपं परचिद्रसायनमयं त्वद्रूपं परचिद्रसायनमयं त्वद्रूपं परचिद्रसायनमयं चेतोहरं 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 शृण्वतां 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 चेतोहरं शृण्वतां चेतोहरं शृण्वतां चेतोहरं शृण्वतां त्वद्रूपं परचिद्रसायनमयं त्वद्रूपं परचिद्रसायनमयं त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वतां चेतोहरं शृण्वतां चेतोहरं शृण्वतां त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वतां त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वतां त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वताम् एवं भूत मनोज्ञता नवसुधा निष्यन्द संदोहनम् एवं भूत मनोज्ञता नवसुधा निष्यन्द संदोहनम् एवं भूत मनोज्ञता नवसुधा निष्यन्द संदोहनम् त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वताम् त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वताम् त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वताम् एवं भूत मनोज्ञता नवसुधा निष्यन्द संदोहनम् त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वताम् एवं भूत मनोज्ञता नवसुधा निष्यन्द संदोहनम् त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वताम् एवं भूत मनोज्ञता नवसुधा निष्यन्द संदोहनम् त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वताम् सद्यः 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 प्रेरयते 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 मतिं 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 मदयते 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 सद्यः प्रेरयते सद्यः प्रेरयते सद्यः प्रेरयते मतिं मदयते मतिं मदयते मतिं मदयते सद्यः प्रेरयते मतिं मदयते सद्यः प्रेरयते मतिं मदयते सद्यः प्रेरयते मतिं मदयते रोमाञ्चयति अङ्गकम् रोमाञ्चयति अङ्गकम्
रोमाञ्चयति अङ्गकम् सद्यः प्रेरयते मतिं मदयते सद्यः प्रेरयते मतिं मदयते सद्यः प्रेरयते मतिं मदयते रोमाञ्चयति अङ्गकम् रोमाञ्चयति अङ्गकम् रोमाञ्चयति अङ्गकम् सद्यः प्रेरयते मतिं मदयते रोमाञ्चयति अङ्गकम् सद्यः प्रेरयते मतिं मदयते रोमाञ्चयति अङ्गकम् सद्यः प्रेरयते मतिं मदयते रोमाञ्चयति अङ्गकम् व्यासिञ्चति अपि व्यासिञ्चति अपि व्यासिञ्चति अपि व्यासिञ्चत्यपि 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 शीतवाष्पविसरैः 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 आनन्दमूर्च्छा उद्भवैः आनन्दमूर्च्छा उद्भवैः आनन्दमूर्च्छा उद्भवैः व्यासिञ्चत्यपि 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 शीतवाष्पविसरैः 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 आनन्दमूर्च्छा उद्भवैः आनन्दमूर्च्छा उद्भवैः आनन्दमूर्च्छा उद्भवैः व्यासिञ्चत्यपि शीतवाष्पविसरैः व्यासिञ्चत्यपि शीतवाष्पविसरैः व्यासिञ्चत्यपि शीतवाष्पविसरैः आनन्दमूर्च्छा उद्भवैः आनन्दमूर्च्छा उद्भवैः आनन्दमूर्च्छा उद्भवैः व्यासिञ्चत्यपि शीतवाष्पविसरैः आनन्दमूर्च्छा उद्भवैः व्यासिञ्चत्यपि शीतवाष्पविसरैः आनन्दमूर्च्छा उद्भवैः व्यासिञ्चत्यपि शीतवाष्पविसरैः आनन्दमूर्च्छा उद्भवैः सद्यः प्रेरयते मतिं मदयते रोमाञ्चयति अङ्गकम् सद्यः प्रेरयते मतिं मदयते रोमाञ्चयति अङ्गकम् सद्यः प्रेरयते मतिं मदयते रोमाञ्चयति अङ्गकम् व्यासिञ्चत्यपि शीतवाष्पविसरैः आनन्दमूर्च्छा उद्भवैः व्यासिञ्चत्यपि शीतवाष्पविसरैः आनन्दमूर्च्छा उद्भवैः व्यासिञ्चत्यपि शीतवाष्पविसरैः आनन्दमूर्च्छा उद्भवैः सद्यः प्रेरयते मतिं मदयते रोमाञ्चयति अङ्गकम् व्यासिञ्चत्यपि शीतवाष्पविसरैः आनन्दमूर्च्छा उद्भवैः सद्यः प्रेरयते मतिं मदयते रोमाञ्चयति अङ्गकम् व्यासिञ्चत्यपि शीतवाष्पविसरैः आनन्दमूर्च्छा उद्भवैः सद्यः प्रेरयते मतिं मदयते रोमाञ्चयति अङ्गकम् व्यासिञ्चत्यपि शीतवाष्पविसरैः आनन्दमूर्च्छा उद्भवैः एवं भूतमनोज्ञता नवसुधा निश्यन्तसन्दोहनम् एवं भूतमनोज्ञता नवसुधा निश्यन्तसन्दोहनम् एवं भूतमनोज्ञता नवसुधा निश्यन्तसन्दोहनम् त्वद्रूपं परचित् रसायमानं चेतोहरं शृण्वताम् त्वद्रूपं परचित् रसायनमयं चेतोहरं शृण्वताम् त्वद्रूपं परचित् रसायनमयं चेतोहरं शृण्वताम् एवं भूतमनोज्ञता नवसुधा निश्यन्तसन्दोहनम् त्वद्रूपं परचित् रसायनमयं चेतोहरं शृण्वताम् एवं भूतमनोज्ञता नवसुधा निश्यन्तसन्दोहनम् त्वद्रूपं परचित् रसायनमयं चेतोहरं शृण्वताम् एवं भूतमनोज्ञता नवसुधा निश्यन्तसन्दोहनम् त्वद्रूपं परचित् रसायनमयं चेतोहरं शृण्वताम् सद्यः प्रेरयते मतिं मदयते रोमाञ्चयति अङ्गकम्
सद्यः प्रेरयते मतिं मदयते रोमाञ्चयति अङ्गकम् सद्यः प्रेरयते मतिं मदयते रोमाञ्चयति अङ्गकम् व्यासिञ्चत्यपि शीतबाष्पविसरैः आनन्दमोच्छा उद्भवैः व्यासिञ्चत्यपि शीतबाष्पविसरैः आनन्दमूर्च्छा उद्भवैः व्यासिञ्चत्यपि शीतबाष्पविसरैः आनन्दमूर्च्छा उद्भवैः सद्यः प्रेरयते मतिं मदयते रोमाञ्चयति अङ्गकम् व्यासिञ्चत्यपि शीतबाष्पविसरैः आनन्दमूर्च्छा उद्भवैः सद्यः प्रेरयते मतिं मदयते रोमाञ्चयति अङ्गकम् व्यासिञ्चत्यपि शीतबाष्पविसरैः आनन्दमूर्च्छा उद्भवैः सद्यः प्रेरयते मतिं मदयते रोमाञ्चयति अङ्गकम् व्यासिञ्चत्यपि शीतबाष्पविसरैः आनन्दमूर्च्छा उद्भवैः एवं भूता मनोज्ञता नवसुधा निष्यन्दसन्दोहनं त्वद्रूपं परचित् रसायनमयं चेतोहरं शृण्वताम् सद्यः प्रेरयते मतिं मदयते रोमाञ्चयति अङ्गकम् व्यासिञ्चत्यपि शीतबाष्पविसरैः आनन्दमूर्च्छा उद्भवैः एवं भूतमनोज्ञता नवसुधा निष्यन्दसन्दोहनं त्वद्रूपं परचित् रसायनमयं चेतोहरं शृण्वताम् सद्यः प्रेरयते मतिं मदयते रोमाञ्चयति अङ्गकम् व्यासिञ्चत्यपि शीतबाष्पविसरैः आनन्दमूर्च्छा उद्भवैः एवं भूतमनोज्ञता नवसुधा निष्यन्दसन्दोहनं त्वद्रूपं परचित् रसायनमयं चेतोहरं शृण्वताम् सद्यः प्रेरयते मतिं मदयते रोमाञ्चयति अङ्गकम् व्यासिञ्चत्यपि शीतबाष्पविसरैः आनन्दमूर्च्छा उद्भवैः एवं भूतमनोज्ञता नवसुधा निष्यन्दसन्दोहनं त्वद्रूपं परचित्रसायनमयं चेतोहरं शृण्वताम् सद्यः प्रेरयते मतिं मदयते रोमाञ्चयति अङ्गकम् व्यासिञ्चत्यपि शीतबाष्पविसरैः आनन्दमूर्च्छा उद्भवैः एवं भूतमनोज्ञता नवसुधा निष्यन्दसन्दोहनं त्वद्रूपं परचित्रसायनमयं चेतोहरं शृण्वताम् सद्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकम् व्यासिञ्चत्यपि शीतबाष्पविसरैः आनन्दमूर्च्छा उद्भवैः एवं भूतमनोज्ञता नवसुधा निष्यन्दसन्दोहनं त्वद्रूपं परचित्रसायनमयं चेतोहरं शृण्वताम् सद्यः प्रेरयते मतिं मदयते रोमाञ्चयति अङ्गकम् व्यासिञ्चत्यपि शीतबाष्पविसरैः आनन्दमूर्च्छा उद्भवैः